ओम श्री परमात्मने नमः। गीताभ्यासे 17-5 अशास्त्रविहितं घोरम प्लस 17-6 कर्षयन्तः शरीरस्थम्। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः। पदच्छेदे अशास्त्रविहितं घोरं तप्यन्ते ये तपः जनाः। दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः। पदच्छेदे दम्भ अहंकार संयुक्ताः कामराग बल अन्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः। पदच्छेदे कर्षयन्तः शरीरस्थं भूतग्रामम् अचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। मां चैव अन्तः शरीरस्थं तान् विद्धि आसुरनिश्चयान्। वाक्यांशः विश्लेषण। I have the columns here. अनुक्रमाङ्कः कर्तृपदीयः, कर्मपदीयः, अन्ये सुबन्ताः, विधेयाः, अव्ययानि, कृदन्ताः, तिङन्ताः। ये अचेतसः शरीरस्थं भूतग्रामं कर्षयन्तः, ये अचेतसः अन्तःशरीरस्थं मां च एव कर्षयन्तः, ये अचेतसः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः जनाः अशास्त्रभीतं घोरं तपः तप्यन्ते। त्वं तान् आसुरनिश्चयान् विद्धि। अन्वयशः शब्दाभ्यासः। ये अचेतसः, ये यत् सर्वनाम अत्र पुल्लिङ्गं प्रथमा बहुवचनम्। अचेतसः अचेतस् विशेषणम् अत्र पुल्लिङ्गं प्रथमा बहुवचनम्। न चेतः यस्य सः अचेताः बहुव्रीहि। चेतस् नॉइटर। चित् करणे असुन consciousness, sense, thinking soul, reasoning faculty, the mind, heart, soul, चेतः प्रसादयति। गच्छति पुरः शरीरं धावति पश्चात् असंस्तुतं चेतः। शरीरस्थं भूतग्रामं कर्षयन्तः। शरीरस्थं शरीरस्थ विशेषणम् अत्र पुल्लिङ्गं द्वितीय एकवचनं। शरीरे तिष्ठन् इति शरीरस्थः। उपपदान्वितः सप्तमी तत्पुरुषः एक्सिस्टिंग इन द बॉडी। भूतग्रामं भूतग्राम पुल्लिङ्गं द्वितीय एकवचनं। भूतानां ग्रामः भूतग्रामः षष्ठी तत्पुरुषः। भूतानां भूत भूक्त मेड टू बी क्रिएटेड विशेषणम् अत्र पुल्लिङ्गं नपुंसकलिङ्गं वा षष्ठी बहुवचनं। ग्रामः पुल्लिङ्गं प्रथमा एकवचनं। ग्रामः ग्रस्मन् आतान्तादेशः। अ विलेज हैमलेट पतने विद्यमानेऽपि ग्रामे रत्नपरीक्षा। त्यजेदेकं कुलस्यार्थे ग्रामस्यार्थे कुलं त्यजेत्। ग्रामं जनपदस्यार्थे स्वात्मार्थे पृथिवीं त्यजेत्। Oh, this is from Hitopadesh. Race, community तथा ग्रामं न पृच्छसि। A multitude, collection of anything. गुणग्राम, इंद्रियग्राम, भूतग्राम, शस्त्रास्त्रग्राम कोविदः। कर्षयन्तः कृष धातोः शत्रुविशेषणं कर्षयत्। अत्र पुल्लिङ्गं प्रथमा बहुवचनं। कृष कृशं विलेखने भ्वादिः प्रथमगणीयः परस्मैपदी द्विकर्मकः अनिट्। टू फार्म, टू प्लो, टू कल्टिवेट। to plow, to draw a line. अंतःशरीरस्थं मां चैव कर्षयन्तः। अंतःशरीरस्थं अंतःशरीरस्थ विशेषणम् अत्र पुल्लिङ्गं द्वितीय एकवचनं। शरीरस्य अन्तः अंतःशरीरम्। अंतःशरीरे तिष्ठन् अंतःशरीरस्थः। उपपदान्वितः सप्तमी तत्पुरुषः। अन्तः
पुल्लिंगम प्रथमा एकवचनम अंत एडजेक्टिव तन पुनाधि अंडरनीथ इनसाइड इनर पार्ट युष्मदीयंच जलांते गृहम इन वाटर अंडरनीथ वाटर सुप्रयुक्तस्य दंभस्य ब्रह्माप्यंतम न गच्छति does not penetrate or dive into wound fathom आशंकितस्यांतम गच्छामि shall dive deep into fully satisfy my doubts शरीरे शरीर नपुंसकलिंगम सप्तमी एकवचनम शरीरम श्रु इरन the body of animals or inanimate objects शरीर माध्यम खलु धर्म साधनम माम अस्मत् सर्वनाम द्वितीया एकवचनम च अव्ययम and एव अव्ययम also दंभाहंकार संयुक्ताः कामरागबलान्विताः जनाः अशास्त्रविहितं घोरं तपः तप्यन्ते दंभाहंकार संयुक्ताः दंभः च अहंकारः च इति दंभाहंकारौ द्वन्द्वः ताभ्यां सह संयुक्ताः दंभाहंकार संयुक्ताः तृतीया तत्पुरुषः दंभः दंभ घय deceit fraud trickery hypocrisy see reference is given from Bhagavad Gita 16.4 arrogance pride ostentation अहंकारः पुल्लिंगम प्रथमा एकवचनम अहमिति ज्ञानं क्रियते अनेन अहम क्रू प्लस घय arrogance ego संयुक्ताः some plus युज क्त of that क्त विशेषण संयुक्त connected with possessed of विशेषणम अत्र पुल्लिंगम प्रथमा बहुवचनम कामराग बलान्विताः कामराग बलान्वित विशेषणम अत्र पुल्लिंगम प्रथमा बहुवचनम कामः च रागः च बलं च कामराग बलानि द्वन्द्वः एतैः अन्विताः कामराग बलान्विताः कामः काम पुल्लिंगम प्रथमा एकवचनम कामः कम घय विश डिजायर संतप्त कामाय this is from Raghuvansham often used with the infinitive form gantu kamah desirous to go sangat sanjayate kamah this is from Bhagavad Gita 2.62 रागः राग पुल्लिंगम प्रथमा एकवचनम रागः रंज भावे घय नि नलोपकृत्वे coloring dyeing tinging red color redness love passion affection raga affection there are other many feeling emotion etc balam bal napusakalingam prathama ekvachanam balam bal ach strength power might vigor kshatriyanam balam yuddham force violence as in balat अन्विताः अनु प्लस इ अन्वि धातोः क्त विशेषणम अन्वित अत्र पुल्लिंगम प्रथमा बहुवचनम अन्वित past participle followed or attended by in company with joined by अमात्य पुत्रैः सवयोभिरन्वितः possessed of having possessing endowed with full of seized or struck with overpowered by जनाः जन पर्सन पुल्लिंगम प्रथमा बहुवचनम अशास्त्र विहित विशेषणम अत्र पुल्लिंगम द्वितीया एकवचनम शास्त्रे विहितम इति शास्त्र विहितम सप्तमी तत्पुरुषः न शास्त्र विहितम इति अशास्त्र विहितम न तत्पुरुषः शास्त्रे शास्त्र नपुंसकलिंगम सप्तमी एकवचनम शास्त्रम शिष्यते अनेन और शास्त्रन
a sacred precept of scriptural injunction. Tasmat Shastram Pramanante Karya Karyavas. In the same Adhyaya 24, 16-24. In the previous Adhyaya 16-20. Iti Guhyatamam Shastram 15-20. Any department of knowledge, science. विहितम विहि अथवा विधा धातोः क्त विशेषणम विहित विहित past participle done performed made acted arranged ordered prescribed decreed विहिता व्यंगिता तेषाम विहितम an order a command decree परतो देव विहिता यतम यत्तम घोरम घोर विशेषण अत्र नपुंसकलिंगम द्वितीय एकवचन घोर एडजेक्टिव घर अच हो घर अच टेरिफिक फ्राइटफुल हॉरिबल ऑफुल घोरम लोके विततमायशः शांता घोराश्च मूढ़ाश्च ओ दिस इज सांख्य कारिका तपः तपः तपस नपुंसकलिंगम द्वितीय एकवचनम पेनांस ऑस्टेरिटी मॉर्टिफिकेशन एटसेट्रा तप्यन्ते तप धातोः लटि प्रथमपुरुषः बहुवचनम तप तपं ऐश्वर्ये टू बी पावरफुल दिवाधिः चतुर्थगणीयः आत्मनेपदी अकर्मकः अनिट् तान् आसुरनिश्चयान् विद्धि तान् तत् सर्वनाम अत्र पुल्लिंगम द्वितीय बहुवचनम आसुरनिश्चयान् आसुरनिश्चय विशेषणम् अत्र पुल्लिंगम द्वितीय बहुवचनम निश्चयेन आसुरः इति आसुरनिश्चयः निश्चयेन निश्चय सर्टन्टी पुल्लिंगम तृतीय एकवचनम आसुर आसुरः आसुर विशेषणं विशेषणं पुल्लिंगम प्रथम बहुवचनम आसुर एडजेक्टिव आसुरी फेमिनिन असुरस्य इदम् अण् opposite of दैव belonging to asuras belonging to evil spirits asuri maya asuri ratrihi infernal demoniacal asuram bhavamashritah and then it says for a full exposition of what constitutes asura conduct see Bhagavad Gita 16.7 to 16.24 विद्धि विद् धातोः लोटि मध्यमपुरुषः एकवचनम विद् विदं ज्ञाने टू अंडरस्टैंड टू लर्न टू नो टू रियलाइज टू एक्सपीरियंस टू बी सैड टू मेडिटेट टू थिंक आदादिः द्वितीयगणिः परस्मैपदी सकर्मकः से अन्वयार्थः ओवरऑल मीनिंग ये अचेतसः दोज हार्टलेस शरीरस्थं भूतग्रामं कर्षयन्तः हु हार्म all embodied creation antasharirastham mam chaiva karshayantah who also harm me who resides deep inside dambha ahankara sanyuktah kamaraga balanvitah janah ashastrabhitam ghoram tapah tapyante those men who practice terrible austerities not as mentioned in the scriptures who are bound in hypocrisy and ego and are endowed with, that is, impelled by, the force of passion for the desired objects. Tan asura nishchayan vidhi. Know them as possessed of demoniacal conviction. Conviction is a good translation for nishchaya. Chando vishlesham. Ashastra vihitam ghoram. Ashtakshani. Hitam gho. Etesham matraha. Eka dve dve. Tapyante tapojanaha. Ashtakshani. तपोज एतेषां मात्राः एका द्वे एका दम्भाहंकार संयुक्ताः अष्टक्षाणि संयुक्ताः अरे it should be रसंयुक्ताः yes र is one sang is two and u is two because of ताः
122 कामरागबलान्वितः अशिक्षाणि बलान्वि एतेषां मात्रः एका द्वे एका अस्मिन् सप्तदशाध्याये पञ्चमे श्लोके अनुष्टुप् छन्दः कर्षयन्तः शरीरस्थम् अष्टरक्षाणि शरीरस्थम् एतेषां मात्रः एका द्वे द्वे भूतग्राममचेतसः अष्टरक्षाणि मचेत एतेषां मात्रः एका द्वे एका माञ्चैवान्तः शरीरस्थम् अष्टरक्षाणि शरीरस्थम् एतेषां मात्रः एका द्वे द्वे तान् विद्यासुरनिश्चयान् अष्टरक्षाणि रनिश्च एतेषां मात्रः एका द्वे एका अस्मिन् सप्तदशाध्याये षष्ठे श्लोके अनुष्टुप् छन्दः स्वाध्यायः notes of self-study. Arjuna's question was, ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः. The part सत्त्वमाहो रजस्तमः was answered in the previous श्लोकः. यजन्ते सात्विका देवान् यक्षरक्षांसि राजसः प्रेतान् भूतगणांश्चैव यजन्ते तामसा जनाः सात्विकाः राजसाः तामसाः. The phrase ashastra-vihitam ghoram tappaha tapyante here has reference to ye shastra-vidhim utsrujya yajante. In Arjuna's question, see shastra-vihitam utsrujya. So here ashastra-vihitam. Especially the word ashastra-vihitam here has direct reference to shastra-vidhim utsrujya. But ashastra-vihitam ghoram tapaha tapyante is an explanation somewhat further to Rajasaha Yaksharakshamsi Yajante. Simple translation of the word tapaha is penance. Generally speaking, tapaha, that is penance, is considered to be something positive. But ghoram tapaha is certainly not positive. So this phrase, ghoram tapaha, introduces the thought that tapaha can be sattvam or rajaha or tamaha. Also, from dhatu yaj, in yajante, we have the word yajnaha, the sacrificial ritual. Generally speaking, yajnaha, the sacrificial ritual, is also considered to be something positive. Of course, the yajnaha as practiced by satvikaha, see yajante satvika devan, is of course satvika, positive. But rajasaha yaksharakshamsi yajante. Yes, yajna can also be satvikaha or rajasaha or tamasa. Basically, trividha bhavati shraddha. Dehinam sa swabhavaja. Satviki rajasi chaiva tamasi chaiti tamshun. Since shraddha is satviki rajasi or tamasi, accordingly, tapaha can be sattvam or rajaha or tamaha. Also, yajnaha can be satvikaha or rajasaha or tamasaha. Hence, the title of this adhyaya is Shraddha Traya Vibhaga Yoga. I love this adhyaya for a very clear logical structure in the delineation, which is very fluent also. Not that similar clear logical structure and fluency is not there in other adhyaya, but to my mind, this one is the best. This Gita Abhyasa is study for learning Sanskrit and Gita together. As studying Sanskrit, the study details Padachhedaha, Vakyamshah Vishleshanam, Shabdabhyasaha, Chando Vishleshanam. As studying Gita, the study details Anvayartha, syntactical meaning, and Swadhyaya, that is notes of self-study, wherein deeper meaning, figures of speech if any, other relevant quotes, including verses from other chapters, are taken note of by way of connecting the dots. This study is Swanta Sukhai for self-containment. Glad to share. The text can be read and downloaded from my uploaded blog spots, to which links are given in the description box. Shubhamastu.